श्रीगणेशाय नमः। मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायः सर्वकर्मविरोधक लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूतिदो भूमिनन्दनः। अङ्गारको यमश्चैव सर्वरोगापहारकः रुष्टेः कर्तापहर्ता च सर्वकामफलप्रदः। एतानि कुजनामानि नित्यं यः श्रद्धया पठेत् ऋणं न जायते तस्य धनं शीघ्रं वाप्नुयात्। धरणीगर्भसम्भूतं विद्युत्कान्तिसमप्रभं कुमारं शक्तिहस्तं च मङ्गलं प्रणमाम्यहं। स्तोत्रं मङ्कारकस्यैतत् पठनीयं सदा नृभिः न तेषां भौमजा पीडा स्वल्पापि भवति क्वचित्। अङ्गारक महाभाग भगवन् भक्तवत्सल त्वां नमामि ममाशेष मृणमाशु विनाशय। ऋणरोगादिदारिद्र्यं ये चान्येयपमृत्यवः भयक्लेशमनस्तापा नश्यन्तु मम सर्वदा। अतिवक्रदुराराध्य भोगमुक्तजितात्मनः तुष्टो ददासि साम्राज्यं रुष्टो हरसि तत्क्षणात्। विरिञ्चि शक्रविष्णूनां मनुष्याणां तु का कथा तेन त्वं सर्वं सत्त्वेन ग्रहराजो महाबलः। पुत्रान् देहि धनं देहि त्वामस्मि शरणं गतः। ऋणदारिद्र्यदुःखेन शत्रूणां च भयात्ततः। एभिः द्वादशभिः श्लोकैः यस्तौति च धरासुतं महती श्रियमाप्नोति यः परो धनदो युवा। इति श्रीस्कन्दपुराणे भार्गवप्रोक्त ऋणमोचकमङ्गलस्तोत्रं सम्पूर्णम्।